सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजं छायायां पारिजातस्य हेमसिंहासनोपरि आसीनम् अम्बुदश्यामं मायदाक्षमलङ्कृतं चन्द्राननं चतुर्बाहुं श्रीवत्साङ्गितवक्षसं रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये। ॐ विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वशर्वशिवस्थानो भूतादिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभूशम्भुरादित्य पुष्कराक्षो महास्वनः अनादिनिधनो दाता विधाता दातुरुत्तमः अप्रमेयो हृषीकेश पद्मनाभो मरप्रभुः विश्वकर्मा मनुस्पष्टा स्तविष्टा स्थविरो ध्रुवः अग्राह्या शाश्वतकृष्णो लोहिताक्षप्रदर्दनः प्रभूतश्रीकुब्धामा पवित्रं मङ्गलं परम् ईशानप्राणदप्राणो ज्येष्ठश्रेष्ठप्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुरादर्शः कृतज्ञकृतिरात्मवान् सुरेशः शरणं शर्मा विश्वरेता प्रजाभवः अहसंवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अज सर्वेश्वरसिद्धा सिद्धिसर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः वसुर्वसुमना सच्च समात्मा संमितः समः